लोभश्चेदगुणेन किं पिशुनता यद्यस्ति किं पातकैः सत्यं चेत्तपसा च किं शुचिमनो यद्यस्ति तीर्थेन किम् सौजन्यं यदि किं निजैस्वमहिमा यद्यस्ति किं मण्डनैः सद्विद्या यदि किं धनैरपयशो यद्यस्ति किं मृत्युना। सर्वेभ्यः नमस्काराः। अस्य पद्यस्य पदच्छेदम् आदौ पश्यामः। लोभः चेत् अगुणेन किं पिशुनता यदि अस्ति किं पातकैः सत्यं चेत् तपसा च किं शुचिमनः यदि अस्ति तीर्थेन किं सौजन्यं यदि किं निजैः स्वमहिमा यदि अस्ति किं मण्डनैः सद्विद्या यदि किं धनैः अपयशः यदि अस्ति किं मृत्युना। अत्र कविः एकैकं गुणम् उक्त्वा गुणं वा अगुणं वा उक्त्वा तदस्ति चेत् अन्यस्य आवश्यकता नास्ति इति वदति। किं किम् उक्तवान् इति वयम् एकैकशः पश्यामः। आदौ सः वदति लोभः चेत् अगुणेन किम्। लोभः इत्युक्ते षड्वैरिषु अन्यतमः। कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यम् इति। तत्र लोभः पापस्य कारणम् इति हितोपदेशे अपि उक्तमस्ति। लोभमूलानि पापानि इत्यपि उक्तिः वर्तते। तन्नाम लोभः इति यदि कश्चन दुर्गुणः अस्ति चेत् अन्यैः दुर्गुणैः भवितव्यमिति नास्ति। न सन्ति चेदपि हानिं करोति लोभः एव। अत्र अगुणेन इति उक्तमस्ति, न गुणः अगुणः। परन्तु अत्र नञर्थः विरोधार्थे अस्ति। नञ्यत्र विरोधार्थे वर्तते। गते पद्ये अभावार्थे आसीत्। वयं दृष्टवन्तः, कारिकां श्रुतवन्तः। षड् अर्थेषु नञर्थः भवति अथवा नञर्थः षड्विधः भवति। अत्र विरोधार्थकः वर्तते। तन्नाम अगुणः इत्युक्ते दुर्गुणः इत्यर्थः। अतः लोभः अस्ति चेत् अन्यैः दुर्गुणैः भवितव्यमिति नास्ति इत्यर्थः। अग्रे वदति यदि पिशुनता अस्ति पातकैः किं। पिशुनता इत्युक्ते पुनः दौष्ट्यमेव। पिशुनो दुर्जनः खलः इति उक्तम्। पिशुनस्य भावः पिशुनता। यदि पिशुनता अस्ति अन्यैः पातकैः किं प्रयोजनं। नाम अन्यैः पातकैः यत् क्रियते तत्सर्वं पिशुनता एव करोति। दौष्ट्यम् अस्तु। अतः पातकं नाम पातयति नरके यत् तत् पातकम्। अस्मान् नरके पातयति इत्यर्थः। तादृशैः पातकैः प्रयोजनं नास्ति, नाम भवितव्यमिति नास्ति। पिशुनता एव सर्वां हानिं करोति इत्यर्थः। सत्यं चेत् तपसा च किम्।
यदि सत्यम् अस्ति, सत्यपालनं वर्तते, मनोवाक्कायकर्मभिः सत्यपालनं करणीयम् इति वदन्ति। सत्यं तथ्यं ऋतं, तथ्यं ऋतम् इति पर्यायपदद्वयम्। मौनात् सत्यं विशेष्यते इति मनुस्मृतिकारः अवदत्। तथैव श्रुतौ अपि सत्ये सर्वं प्रतिष्ठितं, तस्मात् सत्यं परमं वदन्ति इत्यादीनि वचनानि वर्तन्ते। तन्नाम सत्यमेव महत्तपः वर्तते। अतः अन्यविधैः तपोभिः किमपि प्रयोजनं नास्ति, नाम तैः भवितव्यमिति नास्ति, अन्यविधतपाचरणं करणीयमिति नास्ति इति अत्र कविः वदति। सत्यपालनं पर्याप्तं, यथा हरिश्चन्द्रादयः आचन्द्रार्कां कीर्तिं प्राप्तवन्तः, तथा सर्वेपि प्राप्तुं शक्नुवन्ति। शुचिमनः यदि अस्ति तीर्थेन किम्? शुचिमनः, स्वान्तं हृन्मानसं मनः। शुचि इत्युक्ते शुद्धम् इत्यर्थः। शुद्धं मनः यदि अस्ति तीर्थेन, तीर्थं नाम तीर्थक्षेत्रं, काशी, अवन्तिका, मथुरा इत्यादयः, यत्र दैवसान्निध्यं कल्प्यते, तेषां तीर्थस्थानानां दर्शनेन पुण्यभाजनाः भवन्ति जनाः। अतः जनाः तीर्थयात्रार्थं गच्छन्ति। परन्तु यदि शुद्धं मनः वर्तते तर्हि तीर्थस्थानसन्दर्शनमपि नावश्यकम्। यस्वात्मतीर्थे भजते विनिष्क्रियः सः सर्ववित् सर्वगतो मृतो भवेत् इति वचनं वर्तते। नाम यः स्वात्मतीर्थे, आत्मतीर्थं कुत्र वर्तते? अन्तः एव, अस्माकम् अन्तः, अन्तरङ्गे वर्तते। तत्र अस्माभिः ध्यानं करणीयम्। तेन किं भवति? तीर्थक्षेत्रसन्दर्शनम् आवश्यकं न भवति। अस्तु, अग्रे गच्छामः। सौजन्यं यदि किं निजैः, अत्र निजैः इत्यत्र जनेन अथवा बलेन इत्यपि पाठान्तरं वर्तते। सौजन्यम् इत्युक्ते शोभनः जनः, सुजनः, सुजनस्य भावः सौजन्यम्। यदि सौजन्यं वर्तते तर्हि अन्येन बलेन किं प्रयोजनं? नाम सौजन्यमेव बलम्, अथवा सौजन्यमेव जनः, बन्धुः, मित्राणि। इत्युक्ते सौजन्यमेव अस्माकं रक्षणं करोति, भरणं करोति, पोषणं करोति, सर्वं करोति। अतः अन्यैः भवितव्यमिति नास्ति, बन्धुवर्गेण भवितव्यमिति नास्ति, अन्यबलेन भवितव्यमिति नास्ति, अन्यजनानामपि आवश्यकता न भवति। सौजन्यमेव अधिकम् इति कविः अत्र वदति। स्वमहिमा यदि अस्ति किं मण्डनैः? स्वस्य महिमा, स्वमहिमा, यदि स्वस्य महिमा, गरिमा, महत्ता यदि अस्ति तर्हि मण्डनैः,
मण्डनं नाम भूषणम्, अलङ्कारः। अलङ्कारैः किम्? अलङ्कारः केवलं देहम् अलङ्करोति। बाह्यालङ्कारः बाह्यसौन्दर्यं वर्धयति। यदि अन्तःसत्त्वम् अस्ति, अन्तःशक्तिः अस्ति, तर्हि भूषणस्य आवश्यकता न भवति, मण्डनैः प्रयोजनं नास्ति। यदि सद्विद्या अस्ति, सद्विद्या या विद्या सा विद्या या विमुक्तये, या विमुक्तिं दापयति, सा एव विद्या भवति, सा एव सद्विद्या भवति। दुर्विद्यापि अस्ति। यदि विद्यायाः उपयोगः दुष्कार्यार्थं भवति तर्हि सा दुर्विद्या भवति। अत्र सद्विद्या यदि अस्ति, धनैः किम्? धनस्य आवश्यकता न भवति। विद्यया अमृतमश्नुते, सर्वमपि सिद्ध्यति। किं किं न साधयति कल्पलतेव विद्या इत्यपि उक्तिः वर्तते। भर्तृहरिणापि पूर्वेषु पद्येषु अपि एवम् उक्तमस्ति। किमु धनैर्विद्यानमद्या यदि विद्याराजसपूज्यते न तु धनं विद्याविहीनः पशुः वाग्भूषणं भूषणम् इत्यादि वचनैः विद्यायाः महत्ता वर्णिता एव वर्तते। भर्तृहरिणा पूर्वमपि अत्रापि तदेव वदति। अग्रे सः वदति, अपयशः यदि अस्ति तर्हि मृत्युना किम्? मृत्युः इत्युक्ते अन्तो नाशो द्वयोर्मृत्युर्मरणं निधनो स्त्रियां। मरणं। यदि अपयशः अस्ति, अकीर्तिः अस्ति, तर्हि मरणस्य आवश्यकता न भवति। इत्युक्ते मरणाद् अपि अतिरिच्यते। गीतायाम् उक्तवान् अस्ति भगवान् एव, सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते इति। मृच्छकटिकम् इति नाटकेऽपि काचित् उक्तिः वर्तते। न भीतो मरणादस्मि केवलं दूषितं वचः। एवं मरणं कनिष्ठम्, अपयशः एव मरणात् अपि पापकरम् अथवा अधिकं हानिं जनयति इत्यर्थः। मरणं चेत् जीवनं समाप्तं, सत्यं, परन्तु अपयशः यदि आगतं तर्हि मरणादपि अतिरिच्यते इति कविः अत्र वदति। पुनरेकवारम् अर्थं पश्यामः अन्वयसहितं। लोभः चेत् अगुणेन किम्? लोभस्य विषये भागवते अपि कुत्रचित् उक्तिः वर्तते। यशो यशस्विनां शुद्धं श्लाघ्या ये गुणिनां गुणाः लोभः स्वल्पोऽपि तान् हन्ति विश्वं रूपमिवेप्सितम्। यशस्विनां शुद्धं यशः, गुणिनां श्लाघ्या गुणाः, एतान् सर्वान् लोभः, स्वल्पः लोभः अपि हन्ति, नाशं करोति तेषाम्। अतः लोभः चेत् अगुणेन किम्? यदि पिशुनता अस्ति पातकैः किम्? सत्यं चेत् तपसा च किम्? यदि शुचिमनः अस्ति तीर्थेन किम्? यदि सौजन्यं किं निजैः? यदि स्वमहिमा अस्ति
किं मण्डनैः यदि सद्विद्या किं धनैः यदि अपयशः अस्ति मृत्युना किम्। एवम् एतस्य अन्वयः वर्तते। अत्र प्रतीपालङ्कारः विद्यते। आक्षेप उपमानस्य प्रतीपम् इति तस्य लक्षणम्। अत्र वस्तुतः लोभः पुनः दुर्गुणः, लोभः इति उपमेयः, अगुणः इति उपमानं वर्तते। परन्तु उपमानस्य निषेधं करोति अत्र कविः। यदि उपमेयः अस्ति उपमानस्य आवश्यकता नास्ति, यदि लोभः अस्ति अगुणस्य आवश्यकता नास्ति इति आक्षिपति। अतः अत्र प्रतीपालङ्कारः इति विदुषां मतम्। अस्तु, नाम शार्दूलविक्रीडितं वृत्तं वर्तते। एतस्य गानं कृतं विद्वद्भिः डॉक्टर गणपतिभट्टमहाभागैः, अनुसन्धानं महाबलभट्टः, गोवा। धन्यवादः। पुनर्मिलामः।